श्री गणेशाय नमः। विष्णु सहस्रनाम स्तोत्रम। आइए हम विष्णु सहस्रनाम पूरे पाठ को शुद्धता, स्वर और लय से बोलने का अभ्यास करेंगे। सर्वप्रथम हम ध्यान करेंगे। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं। शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं। लक्ष्मीकान्तं कमलनयनं योगिविरधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। लक्ष्मीकान्तं कमलनयनं योगिविरधानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ओम श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसार बन्धनात्, यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानाम् आदिभूताय भूभृते। नमः समस्तभूतानाम् आदिभूताय भूभृते। अनेकरूपरूपाय विष्णवे प्रभविष्णवे। अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं। किमेकं दैवतं लोके किं वाप्येकं परायणं। स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवाः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन् मुच्यते जन्तुर्जन्म संसार बन्धनात्। किं जपन् मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन्नमस्यश्च यजमानस्तमेव च। ध्यायन्नस्तुवन्नमस्यश्च यजमानस्तमेव च। अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरम्। अनाधिनिधनं विष्णुं सर्वलोकमहेश्वरं। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखाधिको भवेत्।
लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं। लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः। परमं यो महत्तेजः परमं यो महत्तपः। परमं यो महद्ब्रह्म परमं यः परायणम्। परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां यो व्ययः पिता। दैवतं देवतानां च भूतानां यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते। विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः। यानि नामानि गौणानि विख्यातानि महात्मनः। ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः। भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः। भूतकृत भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमा गतिः। भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः। योगविदां नेता प्रधानपुरुषेश्वरः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः। सर्वः सर्वः शिवः स्थाणुर्भूतादिर्निधिरव्ययः। सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः। सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महाश्वनः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महाश्वनः। अनादिनिधनो धाता विधाता धारुरुत्तमः। अनादिनिधनो धाता विधाता धारुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः। अप्रमेयो ऋषिकेशः पद्मनाभोऽमरप्रभुः। विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः।
विश्वकर्मा मनुस्त्वष्टा स्थविष्टः स्थविरो ध्रुवः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः आग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धाम ककुब्धाम पवित्रं मङ्गलं परं प्रभूतस्त्रीककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः अजः सर्वेश्वरः सिद्धिः सिद्धिः सर्वादिरच्युतः वृषाकपिरमे आत्मा सर्वयोगविनिःसृतः वृषाकपिरमे आत्मा सर्वयोगविनिःसृतः वसुर्वसुमनाः सत्यः समात्मा संमितः समः वसुर्वसुमनाः सत्यः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भभ्रुर्विश्वयोनिः शुचिस्रवाः रुद्रो बहुशिरा भभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविदभानुर्विश्वक्सेनो जनार्दनः सर्वगः सर्वविदभानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्ट्रश्चतुर्भुजः चतुरात्मा चतुर्व्यूहश्चतुर्दष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशो रमोघा शुचिरुर्जितः उपेन्द्रो वामनः प्रांशो रमोघः शुचिरुर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वैद्यो वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः
अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृधृक अनिर्देश्य वपुः श्रीमान् मे आत्मा महादृधृक महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषसहस्रगवी वाचस्पतिरुदारधीः निमिषो निमिषसहस्रगवी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः अग्रणीर्ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहं संवर्तको वहनि रनिलो धरणीधरः अहं संवर्तको वहनि रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग विश्वभोग विभुः सुप्रसादः सुप्रसन्नात्मा विश्वदृग विश्वभोग विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुषिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः सिद्धार्थः सिद्धिसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः ऋद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृतांशुद्भवो भानुः ससविन्दुः सुरेश्वरः अमृतांशुद्भवो भानुः ससविन्दुः सुरेश्वरः
औषधं जगतः सेतुः सत्यधर्मपराक्रमः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महाशनः युगादिकृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डेन हुषो वृषः इष्टो विशिष्टः शिष्टेष्टः शिखण्डेन हुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो रादिदेवः पुरन्दरः वासुदेवो बृहद्भानो रादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः अनुकूलः शतावर्तः पद्मी पद्मनिभीक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्रिद्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः महर्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः महर्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः है महर्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः महर्धिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सः भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः महीधरो महाभागो वेगवान् मितासनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः परर्धिः
परमस्पष्टास्तुष्टः पुष्टः सुभीक्षणः रामो विरजो मार्गो नेयो नयो नयः रामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो भूर्धर्मयूपो महामखः अनिर्विण्णः स्थविष्टो भूर्धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः शमीहनः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामः शमीहनः। ओम यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं शताङ्गतिः यज्ञयुज्यो महेज्यश्च क्रतुः सत्रं शताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहरो जितक्रोधो वीरबाहुर्विदारणः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुब धर्मकृद्धर्मी सदसतक्षरमक्षरम् धर्मकुब धर्मकृद्धर्मी सदसतक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृदभोक्ता कपीन्द्रो भूरिदक्षिणः शरीरभूतभृदभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरजितपुरुषोत्तमः सोमपोमृतपः सोमः पुरजितपुरुषोत्तमः विनयोजयः सत्यसन्धो दासार्हः सात्वतां पतिः विनयोजयः सत्यसन्धो दशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा
महोदधिसयोऽन्तकः अम्भोनिधिरनन्तात्मा महोदधिसयोऽन्तकः अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनः अजो महार्हः स्वभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः महर्षिः कपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदे महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वेदाः स्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दे वनमाली हलायुधः भगवान् भगहानन्दे वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृशक् सर्वदृग्व्यासो वाचस्पतिरयो निजः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणं संन्यासकृच्छमः शान्तो निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः सृष्टा कुमुदः कुवलेशयः शुभांगः शान्तिदः सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ते निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः अनिवर्ति निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधः श्रीसः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः स्वक्षः स्वङ्गः सतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्नसंशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोधनः
अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः। कालनेमिनिः वीरः शौरिः सूर्यजनेश्वरः। कालनेमिनिः वीरः शौरिः सूर्यजनेश्वरः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः। त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः। कामदेवः कामपालः कामी कान्तः कृतागमः। कामदेवः कामपालः कामी कान्तः कृतागमः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः। पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुरवसुमनाहविः। वसुप्रदो वासुदेवो वसुरवसुमनाहविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः। भूतावासो वासुदेवः सर्वासुनिलयो नलः। भूतावासो वासुदेवः सर्वासुनिलयो नलः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः सतमूर्तिः सनातनः। अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः। अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः। एको नैकः सवहकः किं यत्तत्पदमनुत्तमम्। एको नैकः सवहकः किं यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदिः। सुवर्णवर्णो हेमांगो वरांगश्चन्दनांगदि। वीरः विषमः शून्यो घृताशीरचलश्चलः। वीरः विषमः शून्यो घृताशीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्।
अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधाधराधरः सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारंगः स्तुस्तन्तुवर्धनः शुभांगो लोकसारंगः सुतन्तुस्तन्तुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजये अर्को वाजसनः शृङ्गी जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः कुमुदः कुन्दरः कुन्दः पर्जन्यो पावनो नीलः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः अमृतासो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजित्शत्रुतापनः सुलभः सुव्रतः सिद्धः शत्रुजित्शत्रुतापनः न्यग्रोधोदुम्बरो स्वत्थश्चाणूरान्ध्रनिषूदनः न्यग्रोधोदुम्बरो स्वत्थश्चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनघोचिन्त्यो भयकृदभयनाशनः अमूर्तिरनघोचिन्त्यो भयकृदभयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अणुर्बृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः अधृतः स्वधृतः स्वास्यः प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगी सः सर्वकामदः भारभृत्कथितो योगी योगी सः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वशहो नियन्ता नियमो यमः अपराजितः सर्वशहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः
अभिप्रायः प्रियो प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः अभिप्रायः प्रियार्होर्हः प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सवितारविलोचनः रविर्विरोचनः सूर्यः सवितारविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरव्ययः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः स्वस्तिदः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आरौद्रः कुण्डली चक्री विक्रम्योर्जिति शासनः आरौद्रः कुण्डली चक्री विक्रम्योर्जित शासनः शब्दातिगः शब्दसः शिशिरः सरवरीकरः शब्दातिगः शब्दसः शिशिरः सरवरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः वेदवत्तमो वीतभयः पुण्यश्रवणकीर्तनः वेदवत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः चतुरस्रो गभीरात्मा विदिशो व्याधिशो दिशः अनादिर्भूर्भूयो लक्ष्मीः सुवीरो रुचिराङ्गदः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजनमादिर्भीमो भीमपराक्रमः जननो जनजनमादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजागरः आधारनिलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग्य यज्ञसाधनः यज्ञभृद्यज्ञकृत यज्ञी यज्ञभुग यज्ञसाधनः यज्ञान्तकृत यज्ञ गुह्यम् अन्नमन्नाद एव च यज्ञान्तकृत यज्ञ गुह्यम् अन्नमन्नाद एव च
आत्मयोनिः स्वयं जातो वैखानः सामगायनः। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवकीनन्दनः सृष्टा क्षितिसः पापनाशनः। देवकीनन्दनः सृष्टा क्षितिसः पापनाशनः। शङ्खभृन्नन्द्यकी चक्रे सार्गधनवा गदाधरः। शङ्खभृन्नन्द्यकी चक्रे सार्गधनवा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः। इतीदं कीर्तनीयस्य केशवस्य महात्मनः। नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्। वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः। भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतीतरत्याशु पुरुषः पुरुषोत्तमम्। दुर्गाण्यतीतरत्याशु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित्।
न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्तिः श्रीधृति स्मृतिकीर्तिभिः युज्येतात्मसुखक्षान्तिः श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधिः द्यौः सचन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगदवसे वर्ततेदं कृष्णस्य सचराचरं जगदवसे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च योगो ज्ञानं तथा साङ्ख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितम् पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च पठेद्य इच्छेत पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् विश्वेश्वरमजं देवं जगतः प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्र्यां संहितायां वैयासिक्यामानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णोर्दिव्यसहस्रनाम स्तोत्रं हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्। आशा करते हैं कि आपके लिए यह विष्णु सहस्त्र नाम का उच्चारण उपयोगी साबित हुआ होगा। अगर आपको यह वीडियो अच्छा लगा तो इसको लाइक करें,
अपने हृदय का भाव कमेंट के माध्यम से ज़रूर करें, हमको प्रसन्नता होगी।